अजायत चंद्रमा मनस जात सक्षो सूर्य अजायत श्रोत्रादायश्च प्राणश्च मुखा नाभ्या आसीत् अंतरिक्षम श्रेष्ठा देवः समवर्तता पद्भ्यां मृदिसः श्रोत्रा तथा जत्पुरुखेण हविका देवाजकमतन्वता वसन्तो स्यासीदाजन्द्रितमहासरथविः सप्तास्यासन् परिधस्त्रिः कृताः देवाजद्यन्तन्वाना अवदनं पुरुखं वसुं मादिमेण जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न महिमानः सदन्तरित्र पूर्वे साध्याः शान्तिदेवाः अन्यः संवृतः विधिवैरसास्य विश्वकर्माणः समवर्तताग्रे तस्य कृष्णापि तद्रूपमेति तन्मकृत्य देवतमाज्ञानमग्रे वेदाः वेद पुरुखं महान्तमादित्य वर्णन्तमसः परसातमेव विदित्वादिवेति नान्यः पन्था विद्यते अनाया प्रजापतिशरति।